अथ श्रीपुरुषोत्तमक्षेत्रमहात्म्यम् अष्टादश अध्यायः प्रथमश्लोकात् पञ्चदशश्लोकपर्यन्तम् जैमिनीरुवाच ततः प्रप्रभृते श्रुत्या नृपतेर्बाजिमेधिका तस्यां त्रैलोक्यमभव देकसत्मानिभं दिशः जैमिनी अकथयत् हे द्विजगण तदनन्तरं नरपतेः अश्वमधयज्ञस्य अवशेषे अवभृतस्नानार्थम् उद्योगः प्रारब्धः सञ्जातः तस्मिन् यज्ञे सर्वे त्रैलोक्यवासिनः एकत्रिताः यदा अभवन् त्रिभुवनं तस्मिन् स्थाने गृहमिव प्रतीयमानं सञ्जातम् शास्त्रे स्तोत्री दिवसृग्भिः वर्णक्रमसमुच्चलैः यथा पदस्वरान्यासैरन्नी शब्दास्तिरोहितः वृत्तिप्रभृति ब्रह्मणैः नभस्पर्शि उदात्तात्तिस्वरैः उच्चारितः वर्णक्रमोच्चलपदकदम्बविविधस्तत्र ध्वनिभिः विविधशास्त्रव्यक्त्युच्चारणैः अन्यान्यशब्दसमूह तिरहितः सञ्जातः दीनेभ्य अवारितं तत्र दीयन्ते वञ्चितानि वै नटनर्तकसूतानां साभूत्कल्पद्रुमोपमा तस्मिन् सभामध्ये अनवरतः अर्थार्थीनाम् अभिलषितद्रव्यसमूह वितरितः सञ्जातः यज्ञसभायां नटः नर्तकः स्तुतिपाठकः च कल्पतरुस्वरूपः सञ्जातः तन्मध्ये अवभूते स्नातुं कृता यत्रोपकारिका दक्षिणे तटभूदेशे बिल्वेश्वरसमीपता नियुक्ताः सेवकारज्ञ ससम्भ्रमम् उपस्थिता निवेदयन्त नृपतिं हुताञ्जलिपुटात्तिजः दक्षिणसागरतटे बिल्लुश्वर शिवस्य समीपे अवभूतस्नाननिमित्तं सर्वे सेवकाः नियुक्ताः आसन् ते नरपतेः समीपे अतिससम्भ्रमं सम्भ्रमेण सह उपस्थितसन् कृताञ्जलिपुटसन् तेभ्य नरपतिभ्य निवेदनं कृतवन्तः देवदृष्टमहावृक्ष तटभूमौ महोदधे प्रविष्टाग्रहसमुद्रान्त कल्लळप्लवमूलकः हि देव महासमुद्रः तटभूमौ एकः महावृक्षः दृश्यते अस्य अग्रभागे समुद्रमध्ये प्रविष्टः मूलदेश जलीयतरङ्गैः प्लावितः भवति मञ्जिष्णावर्णः सर्वत्र शङ्खचक्रङ्कितः प्लवान् स्नानवेश्म समीपे असौ दृष्टस्माभिः परमद्भुतः उक्तमहावृक्षस्य समस्त अवयवः रक्तवर्णः शङ्खचक्रचिह्नैः चिह्नितः अस्य स्नानगृहस्य समीपे दृश्यते यादृशं दृश्यते तत्तु अद्भुतं प्रतीयते न दृष्टपूर्ववृक्षयम् उत्यत्सूर्यनिभंसुना गन्धेन वसयन् सर्वान् तटभूमिं सुगन्धिना हि अदृष्टपूर्वः अयम् अदृष्टपूर्वः वृक्षः स्वतेजसा उदितः सूर्यसदृशं सर्वं प्रदेशम् आलोकितकरणेन सह तटभूमिं स्वकीयसुगन्धिद्वारा आमोदितां करोति द्रुमः साधारणनायं लक्ष्यते देवभूरुः कश्चिद्देव स्थुराव्याजात् आगत लक्ष्यते ध्रुवम् अयं साधारणवृक्ष नास्ति देववृक्ष इति परिलक्ष्यते अथवा निश्चितरूपेण देवता
तरुरूपं धारयित्वा समागताः सन्ति इति प्रतीयते। नियुक्तानां वचः श्रुत्वा राजा नारदम् अब्रवीत् तद्भिन्नं निमित्तं यद्दृष्टं तरुश्रेष्ठं वदन्ति ते। नरपतिना नियुक्तः नियुक्तभृत्यानाम् इत्थं वाक्यं श्रुत्वा नारदम् अपृच्छत्, ये इमं वृक्षश्रेष्ठं तरुश्रेष्ठम् इति वर्णयन्ति, तेभ्यः के कस्मात् कारणात् ते अत्र दृश्यमानः भवन्ति। नारदः प्रहसन् वाक्यम् उवाच नृपसत्तमम्, पूर्णाहूति समाप्नातु यथा स्यात् सफलाक्रतुः। सहस्यमुखेन नारद अकथयत्, हे नृपश्रेष्ठ, भवान् अधुना पूर्णाहुतिसमापनं कुर्वन्तु। यस्य फलस्वरूपं यज्ञः कर्म सफलं भविष्यति। उपस्थितं ते तत्फाक्यं स्वप्ने चतृष्टवान् पुरा, श्वेतदीपे विश्वमूर्ति दृष्टयो विष्णुरप्यया। तदङ्गस्खलितं रोम तरुत्वम् उपपत्यते, हंसावतार स्तस्कूर्यः पृथिव्यां परमेष्टिनः। भवतः सौभाग्यम् उपस्थितं सञ्जातं, भवान् अस्मात् पूर्वं स्वप्नावस्थायां यस्य श्वेतदीपवासिनाम् अव्य विश्वमूर्ति विष्णु दर्शनं श्वेतदीपवासिनः अकुर्वन् तस्य अङ्गसमुद्भूतः रमः रोमः स्खलितः सन् तरुरूपं धारणम् अकरत्। भक्तवत्सलभगवान् पृथिव्यां स्वस्य अंशावतारस्वरूपं त्राणरूपं नीत्वा अवतीर्णः सञ्जातः। तद्रूपावतरं याति भगवान् भक्तवत्सलः, द्रोमह्यपुरुष यसो भोजनं भाजनं नस्य दर्शने। तमृते पुरुष व्यक्र पृथिव्यां नृपसत्तमः, हे नृपसत्तमः, हे नृपः, त्वं नृपश्रेष्ठ, त्वं विना पृथिव्या अन्यत् किमपि इमम् अपौरुषेयवृक्षं द्रष्टुं केऽपि योग्याः न सन्तीति। त्वद्भाग्यवशतः सर्वलोकानां नयनातिथिः भविष्यति महाराज सर्वकल्मषनाशनः। समाप्यावभृतस्नानं तटन्ति सरितां पतेः, उत्सवं सुमहात् कृत्वा कृतकौतुकमङ्गलम्। महावेद्यां स्थापयात्र यज्ञीशं तरुरूपिणं, हे महाराजन्, भवतः भाग्यवशात् सर्वेषां मनुष्याणां नयनपथस्य अतिथिशान् सः सर्वेषां पापराशीन् नाशयिष्यति, नाशं करिष्यति वा। भवान् समुद्रतटे अवभृतस्नानं समाप्त्यनन्तरं महति वेद्याः उपरि भागे इमं तरुरूपं यज्ञेश्वरं सुसमृद्ध उत्सवेन सह कौतुकं मङ्गलाचरणं कृत्वा स्थापयतु। ॐ